अङ्गम् हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा वदने मुरारे

भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालि ललितोरसिकैटभारेः धाराधरे स्फुरति आतडिदङ्गनेव मातुः समस्त जगताम् भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तम् पदम् प्रथमतः खलु यत् प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्थम् मन्दालसञ्चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दिवरोदर इष्टाविशिष्टमतयोऽपि यया दयार्द्रदृष्ट्या सुलभं लभन्ते दृष्टिः प्रकृष्ट पुष्टिं दीप्तिरिष्टाम् पुष्टिम् कृषिष्ट मम पुष्करविष्टरायाः दत्या दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीयचिराय दूरम् नारायणप्रणयिनी नयनाभुवाह गीर्देवतेति गरुड्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै कस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु सुखकर्मफलप्रसूत्यै प्रत्यै नमोऽस्तु रमणीयगुणार्णमायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोस्तु नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापराय नमोऽस्तु शाम्णायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोस्तु, नमोस्तु, नमोस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरचितायै नमोऽस्तु नन्दात्मजवल्लभाई सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदान विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु मानी यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलात्तसम्पदः सन्तनोति वचनाङ्गमानसै त्वां मुरारिहृदयेश्वरीं भजे सदसि जनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्धस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुतानी प्रातर्नमामि जगतां जननीम शेषलोकाधिनाथगृहिणीममृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चना प्रथमं पात्रमकृत्रिमं दयाया स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयी त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभागिनः भवन्ति ते भुवि बुध भवन्ति ते भुवि बुध